ओम नम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं दर्शासि त्वमेव केवलं हरतासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं सर्वं जगतं तत्त्वो जायते सर्वं जगतं त्वयि तिष्ठति सर्वं जगतं त्वयि निमेष्यति सर्वं जगतं त्वयि पृच्छ्यते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्त्रत्रयातीतः त्वं देहत्रयातीतः कालत्रयातीतः त्वं मूलाधारतोऽपि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरो अनादिपूर्वमध्याय वर्णादि तदनन्तरम् अनुस्वारः परतः अनतेन तुलसितं तारेण रुद्धम् गणेश विद्या गणकृषिः विचरति गायत्री छन्दः गणपतिर्देवता ओम गंगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं तदञ्च वरदं हस्ते विप्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकं रक्तवासतां रक्तगन्धां रक्ताङ्गं रक्तपुष्पे सुपूजितां भक्तामुखं पिनन्देवं जगत्कारणमुच्यताम् आविर्भूतं सृष्ट्याभो प्रकृते पुरुषात् पराम् एवं ध्यायन्ति यो नित्यां स योगी योगिनां